आर्यावृत्ताहं ब्रह्मावृत्तैकदेशे श्री अर्बुदारण्यप्रदेशे कुमारिका नाम क्षेत्रे भगवती राजराजेश्वरी सुन्दा देव्याः तीर्थस्य उत्तरदिग्भागे जालोर नगरे श्री आत्मानंद सरस्वती धाम परिसरे यज्ञशालायाम् अद्य 46.24 शालिवाहन शके तदनुसार क्रोधीनां संवत्सरे तथा 81.81 विक्रम वर्षे तदनुसार अनलनां संवत्सरे रवि दक्षिणायने वर्षा ऋतौ महामांगल्य महाफलप्रदमासे मासोत्तमे मासे पुण्य पवित्र मासे भाद्रपद मासे शुक्लपक्षे शुक्लायां त्रयोदश्यां तिथौ वार श्रेष्ठ चंद्रभासरे अद्य धनिष्ठा नक्षत्रे सुकर्मा योगे केतिलकरणे कुंभराशिदे चंद्रे सिंहराशिदे सूर्ये वृषभराशिदे देवगुरु तथा कन्या राशि दैत्यगुरु शेषेषु ग्रहेषु यथानुरांसांसेषु तत्सुं एवं ग्रहगुणगुणं विशिष्टायां शुभण्यसितौ रघुगोत्रः यथा प्रवर शाखाध्यायिनः दंडी स्वामी श्री देवानंद सरस्वती जी महाराज अहं ममात्मनः श्रुति सपरिवारस्य गुरुबान्धवानां च आत्मनः श्रुति स्मृति पुराणोक्त पुण्यफल प्राप्ति अर्थं जन्म जन्मांतरार्जित वा कायिक वाचिक आदि समस्त पाप किल्बिष दुःख दारिद्र्य भय क्लेश रोग जरा पीडा अपमृत्यु आदि निशेष निवारण पूर्वकम दीर्घायु धनधान्यादि समृद्धि अर्थम आधिदैविक आधिभौतिक आध्यात्मिक त्रिविध ताप उपशमन अर्थम सर्वत्र यशो विजय लाभादि प्राप्ति अर्थम आदित्यादि नवग्रह देवता अनुकूलता सिद्ध्यर्थम इंद्रादि दशदिक्पाल देवता प्रसन्नता अर्थम तथा च साधु महात्मा जनानां ब्रह्मज्ञान वृद्धि अर्थम ब्राह्मणानां तपो वृद्ध्यर्थं क्षत्रियाणां तेजो वृद्ध्यर्थं वैश्यानां व्यापार वृद्ध्यर्थं सद्धर्म सद्विद्या।